ओम् नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः दशकं रामायणकथा हनुमत्सङ्गमं वरे गीर्वाणैरर्थ्यमानो दशमुखनिदनम् कोसलेश्वस्य शृङ्गे पुत्र्यामिष्टिमिष्ट्वा दधुषिदशरदक्ष्मा प्रदे पायसाग्रिम् तद्भुक्त्या तत्पुरन्द्रेष्वपि तिसृषु समम् जातगर्भासुजातो लक्ष्मणेन स्वयमथ सर्वत्र गोविन्द नाम सङ्कीर्तनम् गोविन्द गोविन्द कोदण्डी कौशिकस्य क्रतुवरमवितुम् लक्ष्मणेनानुयातो यातो भूस्तात् मुनिकथितमनुद्वन्द्वशान्दा त्वकेद नृणां त्राणाय बाणे मुनिवजनबलात् ताडकां पाठयित्वा लब्ध्वास्मादस्त्र मुनिवनमगमो देवसिद्धाश्रमाख्यम् मारीचं मखशिरसि शरैरण्य रक्षासि निख्नन् कल्या कुर्वन्न हल्या पथिपदरजसा प्राप्य वै देह गेहम् लब्ध्वा राज्यं प्रातिष्ठधास्तुम् त्रिभिरपि च समं भ्राद्रवीरै सदारै आरुन्धानेरुशान्धे भृगुकुलतिलके सङ्ग्रमय्यस्वतेजो या ते यातोऽस्य योध्या सुखमिह निवसन् शत्रु ेनैकदाधो गदवधि भरदे मातुलस्याधिवासन् तातारब्धोऽभिषेकस्तव किल बिहद केकयाधीशपुत्र्या तातो तातोक्त्यायातु कामो वनमनुजवधूसंयुतश्चापधार पौरानारुध्यमार्गे गुहनिलयगदस्तु जडाचिरधारी नावासन् वीर्य गङ्गामधिपदविपुनस्तम् भरद्वाजमारा नत्वा तद्वाक्यहेतोरतिसुखमवसश्चित्रकूडे गिरीन्द्रे श्रुत्वा पुत्रार्थिकिन्नं खलु भरदमुगात् स्वर्गया तं स्वता तत्तो दत्त्वा निदधिद भरदे पातु गा मेदिनी च अत्रिं नत्वा दघत्वा वनमति दण्ड त्वा दैत्यम् विराधम् सुगतिमगलयश्चारुभो शारभङ्गी नत्वागस्त्यम् समस्ता शरदिकरसपत्राकृतिम् तापसीभ्य प्रत्यश्रौषि प्रियैषी तदनुजमुनिना वैष्णवे दिव्यचापे ब्रह्मास्त्रे चापि दत्ते पथि वीक्ष्य भूयो जडायुं मोदा गोदातडादे परिरमसि पुरा पञ्चवट्या प्ताय शूर्पनख्या मदनचल हृदैरर्थनैर्निस्सहात्मा तां सौमित्रौ विसृज्य प्रफलतमरुषातेन निर्लूननासा दृष्ट्वैना दुष्टचित्तं करमपि पतितं दूषणं चक्रमूर्धम् व्याहिंसीराशरानप्ययुत समधिका तत्क्षणा दक्षतो सोदर्या सारसाक्ष्या स्पृहितमनुगद प्रावधीर्भाणघादम् तन्मायाक्रन्द रावणस्ता, रावणस्तामहाशीर् तेनार्तो वि त्वमन्दोपायलाभा भूयस्तन्य हृददशमुगस्त्वद्वदू मध्वे या ते जडाय दिवमत प्रेतकार्यम् गृह्णानां तं कबन्धम् जगलित शबरी प्रेक्ष्यपम् वातडेतुम् सम्प्राप्तो वातसूनुम् दृशमुदितमना पाहि वातालयेश भूयस्तन्यम् विचिन्वन्न हृद दशमुखस्त्वेत्युक्त्वा या ते जडाय दिवमत सुहृदप्रातनो प्रीतकार्यम् गृह्णा तं कबन्द जगदि दशबरि प्रेक्ष्यपं त्वं सम्प्राप्तो वातसूनुं वृषमुदिदमनापा सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द बिंद गोविन्दा